पुरुषोत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेश शरणं शर्मा विश्वनेता प्रजाभवः। असंवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः। वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमना सत्यः समात्मा संविदः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुचिश्रवाः। अमृतः शाश्वतस्थानुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः। चतुरात्मा चतुर्योः।